अध नवग्रहध्यानो आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः। जपाकुसुमसङ्काशम् काश्यपेयम् महाद्युतिम् तमोरि सर्वपापघ्नम् प्रणतोऽस्मि दिवाकरो। दधिशङ्खतुषाराभम् क्षीरार्णवसमुद्भवो नमामि शशिनम् सोमो शम्भोर्मकुटभूषणो। धरणे गर्भसम्भूतम् विद्युत्कान्तिसमप्रभम् कुमारम् शक्तिहस्तम् च तम् मङ्गलम् प्रणमाम्यहम्। प्रियङ्गुलिकास्याम रूपेणा प्रतिमम् बुधम् सौम्यम् सौम्यगुणोपेतम् तम् बुधम् प्रणमाम्यहम्। देवानाम् च ऋषीणाम् च गुरुम् काञ्चन सन्निभम् बुद्धिमन्तम् त्रिलोकेशम् तन्नमामि बृहस्पतिम्। हिमकुन्दमृळालाभम् दैत्यानाम् परमम् गुरो सर्वशास्त्रप्रवक्तारम् भार्गवम् प्रणमाम्यहम्। नीलाञ्जनसमाभासौ रविपुत्रम् यमाग्रजौ छायामार्ताण्डसम्भूतौ तन्नमामि शनैश्चरौ। अर्धकायम् महावीर्यम् चन्द्रादित्यविमर्दनौ सिंहिकागर्भसम्भूतम् तम् राहुम् प्रणमाम्यहम्। पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकौ रौद्रम् रौद्रात्मकम् घोरम् तम् केतुम् प्रणमाम्यहम्। इति व्यासमुखोद्गीतम् यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति। नरनारेणुपाणाम् च भवेर्दुःस्वप्ननाशनौ ऐश्वर्यमतुलम् तेषाम् आरोग्यम् पुष्टिवर्धनौ। ग्रहनक्षत्रजाः पीडाः तस्कराग्निसमुद्भवाः तत्सर्वा प्रशमम् यान्ति व्यासो ब्रूते न संशयः। इति नवग्रहध्यानौ।